अभिवादये अहमस्मि गवीषत् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनस्य समापनम् अद्य। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः कुर्यात् समापनसत्रे सम्बोधनम्। प्रवासी भारतीय सम्मान पुरस्काराणाम् अपि अत्र भवेत् वितरणम्। दिल्ली विधानसभा निर्वाचनाय प्रकाशिता भवेत् अधिसूचना। अद्य प्रभृति जनवरी मासस्य 17 दिनाङ्कं यावत् नामाङ्कनं कर्तुं प्रभवेयुः प्रत्याशिनः। भाजपेति दलेन अद्य आकारितं केन्द्रीय निर्वाचन समितेः उपवेशनम्। हश मनी केस् इत्येतस्मिन् प्रकरणे डोनाल्ड ट्रम्प इत्येतदर्थम् अद्य भवेत् दण्डविधानम्। जनवरी मासस्य 20 दिनाङ्के संयुक्तराज्य अमेरिकादेशस्य नूतनराष्ट्रपतित्वेन शपथग्रहणात् पूर्वं सङ्कटापन्नः ट्रम्प इत्येषः। दिल्ली अथ राष्ट्रीय राजधानी क्षेत्रं समेत्य उत्तरभारते घननिहारस्थितिः दृश्यता न्यूनतां गता इत्येतेन कारणेन रेलयानानां विमानानां च परिचालने प्रभावः। अथ वार्ताः विस्तरेण। भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनस्य अद्य समापनं भवेत्। अत्रान्तरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः एतत् समापनसत्रं सम्बोधयेत्। प्रवासी भारतीय सम्मान पुरस्काराणाम् अपि एतस्मिन् एव समापनसत्रे वितरणं भवेत्। ध्येयं यत् समारोहे अद्य अनेकानि सत्राणि आयोक्ष्यन्ते। अवधेयं यत् प्रवासी भारतीय दिवसः विदेशमन्त्रालयस्य मुख्यः कार्यक्रमः अस्ति, यः हि भारतस्य विभिन्नक्षेत्रगतायाः विविधतायाः प्रगतेः च प्रदर्शनार्थं विभिन्नेषु नगरेषु जनवरी मासस्य 9 दिनाङ्कतः आयोज्यमानमस्ति। द्विवर्षावधौ आयोज्यमानस्य प्रवासी भारतीय दिवस सम्मेलनस्य उद्देश्यं प्रवासी भारतीयैः निजमातृभूमेः कृते कृतस्य योगदानस्य सम्माननम् अस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी जीनोम इंडिया प्रोजेक्ट इत्येतदालक्ष्य देशं सम्बोधितवान्। असौ उक्तवान् यत् अधुना भारतेन अनुसन्धानक्षेत्रे ऐतिहासिकः पदक्षेपः कृतः। 5 वर्षेभ्यः पूर्वं जीनोम इंडिया इत्येषा परियोजना स्वीकृता आसीत्। एतन्मध्ये सत्सु अपि कोविड संक्रमणादिषु समाह्वानेषु अस्माकं वैज्ञानिकाः अत्यन्तं परिश्रमेण एतत् कार्यं पूर्णं कृतवन्तः। प्रधानमन्त्री उक्तवान् यत् एतया परियोजनया देशस्य विभिन्नभागेषु निवसतां 10,000-अधिकानां जनानां जीनोम सीक्वेन्सिंग् इति वंशानुक्रमसम्बद्धं निरीक्षणं कृतं गतम् इति। जीनोम इंडिया प्रोजेक्ट भारत की बायोटेक्नोलॉजी रिवॉल्यूशन का एक महत्वपूर्ण पड़ाव है। मुझे बताया गया है कि इस प्रोजेक्ट की मदद से हम देश में एक डाइवर्स जेनेटिक रिसोर्स बनाने में सफल हुए हैं। इस प्रोजेक्ट के तहत देश में अलग अलग आबादियों से जुड़े 10,000 लोगों की जीनोम सीक्वेंसिंग की गई है। अब ये डेटा हमारे वैज्ञानिकों को, रिसर्चर्स को उपलब्ध होने जा रहा है। इससे हमारे स्कॉलर्स को, हमारे साइंटिस्ट को भारत का जेनेटिक लैंडस्केप समझने में बहुत बड़ी मदद मिलेगी। प्रधानमंत्री नरेंद्र मोदी ओडिशा राज्यस्य भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनस्य उद्घाटनसत्रं सम्बोधितवान्। तत्र प्रवासी भारतीय दिवस सम्मेलनं भारतप्रशासनस्य मुख्यः कार्यक्रमः अस्ति। एषः कार्यक्रमः भारतीय प्रवासिभ्यः परस्परं सम्पर्कं कर्तुं, संवादं च कर्तुम् अवसरं प्रददाति। ऐषमः प्रवासी भारतीय दिवस सम्मेलनम् ओडिशा राज्यस्य प्रशासनेन
तेषां च सहकारेण भुवनेश्वरे आयोज्यमानमस्ति। सम्मेलनस्य च विषयः अस्ति विकसितभारतार्थं प्रवासिभारतीयानां योगदानम् इति। प्रधानमन्त्री नरेन्द्रमोदी सम्मेलने स्वीयोद्बोधनक्रमे उक्तवान् यत् भारतीयाः यस्मिन् कस्मिन्नपि देशं गच्छन्ति तत्र अत्यन्तं लीलया युक्ताः भवन्ति। असौ उक्तवान् यत् प्रवासिभारतीयानां हृत्सु भारतं समवायसम्बन्धेन तिष्ठति इति। प्रधानमन्त्री प्रवासी भारतीय एक्सप्रेस इत्येतस्य रेलयानस्य उद्घाटनयात्रामपि हरितध्वजं प्रदर्श्य समारब्धवान्। प्रवासी भारतीयेभ्यः एतत् विशेषपर्यटकरेलयानं भवेत्। रेलयानमिदं निजामुद्दीन रेलस्थानकात् प्रस्थाय त्रिसप्ताहावधौ पर्यटनदृशा धार्मिकदृशा च महत्त्वपूर्णानि स्थलानि गच्छेत्। प्रवासी भारतीय एक्सप्रेस इति रेलयानस्य सञ्चालनं प्रवासी तीर्थदर्शनयोजनायाः अन्तर्गतं कृतमस्ति इति। केन्द्रीय मंत्री अश्विनी वैष्णवः अपि भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनं संबोधितवान्। स्वीये संबोधने असौ भारतद्वारा सततोर्जा विकासक्षेत्रे लक्ष्यत्रयस्य पूर्तिविषयं सबलम् उक्तवान्। We are manufacturing our own silicon ingots, which are then used to, that's happening in Gujarat, which are then used to manufacture the photovoltaic cells. So those are the things on which the country is very focused. One, increasing the power generation capacity from renewable sources. Already reached 45%, and that would be probably more than any other country among the top 10 economies by GDP. Second, developing technologies which are very core to the sustainable power, sustainable energy value chain. Third, investing in production of materials and items which go into the value chain of sustainable energy. तत्रैव प्रवासी भारतीय दिवस कार्यक्रमावधौ विदेशमन्त्री डॉ एस जयशंकरः अपि सम्बोधनं कृतवान्। असौ उक्तवान् यत् एतस्मिन् वैश्विकयुगे प्रवासी समुदायः नित्यं महत्त्वपूर्णः जायमानः अस्ति। सहैव असौ उक्तवान् यत् भारते वयं यानि जनकेन्द्रितानि परिवर्तनानि संवर्धयन्तः स्मः तेभ्यः परिवर्तनेभ्यः प्रवासी समुदायः अपि लाभान्वितः भवति इति। निर्वाचनायोगः अद्य दिल्ली विधानसभा निर्वाचनाय अधिसूचनां प्रकाशयेत्। अतः परं प्रत्याशिनः अद्य आरभ्य जनवरी मासस्य 17 दिनाङ्कं यावत् नामाङ्कनं कर्तुं शक्ष्यन्ति। तत्रैव नामाङ्कनपत्राणाम् अन्वीक्षणं जनवरी मासस्य 18 दिनाङ्के भविष्यति। तावत् प्रत्याशिनः प्रवर्तमानमासस्य 20 दिनाङ्कं यावत् नाम प्रत्यावर्तनं कर्तुं योग्याः भविष्यन्ति। ध्येयं यत् दिल्ली विधानसभा निर्वाचनदिनाङ्कानां घोषणायाः अनन्तरम् अत्र निर्वाचनपराः गतिविधयः तीव्रीभूताः। भाजपा कांग्रेस इति दलद्वयं समेत्य शासनाधिरूढम् आपदलम् अपि ऐषमः विधानसभा निर्वाचनमुद्दिश्य प्रत्याशिनां चयने संलग्नानि सन्ति। जस्टिन ट्रूडो इत्येतस्य प्रधानमन्त्रिपदत्यागप्रक्रियावधौ कनाडादेशः आगामिनं निर्वाचनानन्तरं भारतीयमूलस्य प्रधानमन्त्रिणं प्राप्स्यति न वा एषः प्रश्नः समेषां मनसि अस्ति। यतोहि कनाडादेशे भारतीयमूलस्य सांसदः चन्द्र आर्य इत्यसौ प्रधानमन्त्रिनिर्वाचनाय समुत्सुकः अस्ति। स्वयोग्यतां च ख्यापयन् असौ चन्द्र आर्यः इत्येषः सामाजिके सञ्जालपटले एक्स इत्यत्र प्रकाशितवान् यत् अहं कनाडादेशस्य अग्रिमप्रधानमन्त्रिपदाय निर्वाचनं स्पर्धे, येन अस्माकं देशस्य पुनर्निर्माणं भवेत् अथ समेषां कृते समृद्धिः सुनिश्चिता भवेत्। अहं तादृशस्य प्रशासनस्य नेतृत्वं कर्तुं सज्जः अस्मि। वयम् अनेकाः समस्याः सम्मुखीकुर्मः याः हि खलु नैव कदापि सम्मुखीकृतं गताः। एतासां समस्यानां समाधानाय कठिनविकल्पानाम् आवश्यकता भविष्यति इति। राजधानीं दिल्लीं समेत्य सम्पूर्णे अपि उत्तरभारते शीतप्रकोपेण निहारकारणेन च जनजीवनं दुष्प्रभावितमस्ति। ऋतुविज्ञानविभागेन उत्तरप्रदेश हरियाणा चण्डीगढस्थलानां कतिपयस्थानेषु आगामिनं दिनद्वयं यावत् निहाराच्छादनस्थितेः सम्भावना प्रकटिता आसीत्। अथ महाकुम्भसम्बद्धा वार्ता।
संगमतटे प्रयागराजे भव्यमहाकुम्भस्य आयोजनं विधीयमानमस्ति। एतस्मिन् क्रमे गतदिने जगद्गुरोः शङ्कराचार्यस्य स्वामिनः अविमुक्तेश्वरानन्दसरस्वतीवर्यस्य नगरप्रवेशः सोत्साहं सञ्जातः। नगरप्रवेशावधौ अश्वादिषु स्थित्वा नादपुरस्सरं मण्डलेश्वराः महामण्डलेश्वराः जगद्गुरवः अथ सन्न्यासिनः रामबाग पत्थरचट्टी इत्यतः समारभ्य कुम्भनगरक्षेत्रं यावत् प्राप्तवन्तः। तत्र च तेषां भव्यं स्वागतम् अधिकारिणः कृतवन्तः। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।